जगज्जालपालं कचत्कण्ठमालं शरच्चन्द्रपालं महादैत्यकालं नीलकायं दुरावारमायं सुपद्मासहायं भजेहं भजेहं सदाम्भोदिवासं गलत्पुष्पहासम् जगत्सन्निवासं शतादित्यभासं गदाचक्रशस्त्रं लसीतवस्त्रम् असचारुवक्त्रं भजेहं भजेहं रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारम् सिदानन्दरूपं मनोहारिरूपं धृतानेकरूपं भजेहं भजेहं जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं दृढं विश्वसेतुं भजेहं भजेहं दृतां नायगानं खगादीशयानं विमुक्ते निदानं हरारातिमानं स्वभक्तानुकूलं जगद्रुक्षमूलं निरस्तार्थशूलं भजेहं भजेहम् समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृदाकाशदेशं सदा दिव्यदेहं विमुक्ताखिलेऽहं सुवैकुन्तगेऽहं भजेहं भजेहं सुरालीबलिष्ठम् त्रिलोकी वरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं भवाम्भोधितीरं भजेहं भजेहं रमावामभागं तलाविष्टनागम् ृथादीनयागं गता रागरागं मुनीन्द्रैः सुगीतं सुरैः संकरितं गुणैगैरतीतं भजेहं भजेहम् इदं यस्तु नित्यं समादाय तम् ठेदस्तकं कण्ठहारं मुरारेः सविष्णोर्विशोकं ध्रुवं याति लोकं जराजन्मशोकं पुनर्विन्दतेन इति श्रीमत्परमहंसस्वामिब्रह्मानन्दविरचितं श्रीहरिस्तोत्रम् Mae'n rhaid i chi ddweud y gwirionedd y byddwch chi'n gallu gwneud hynny.